अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्धनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः। अथ ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बन्तपद्मासनस्थं पीतं वासौवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतं रोचटामण्डलं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रवत्सरम् एकैकमक्षरं पुंसां महापातकनाशनं ज्ञात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितूर्णधनुर्बाणपाणिं नग्नं चरान्तकं स्वलीलया जगत्रातं मामे पोतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघव पातु बालं दशरथात्मजः कौसल्ययो दृशौ पातो विश्वामित्रप्रियश्री घ्राणं पातो मकत्रातमुखं सौमित्रिवत्सलः जिह्वां विद्यानिधि पातो कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातो भुजौ भग्नेशकर्मकः करो सीतापते पातो हृदयं जामदग्निचित्तमद्यं पातो करत्मं सेनाभिं जाम्बुदाश्रयः सुग्रीवेशकटे पातो शक्तिनि हनुमत्प्रभो पूर्व रघोत्तम पातो रक्षकुलविनाशकृता जानने सेतुकृत्पातो जङ्गे दशमुखान्तकः पादो विभीषण रामकिलं वपुः एतां रामबलोपेतं रक्षां यस्य कृते पठेत् सचिराय सखे पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चर्मचारिणः न दृष्टमपि शक्तस्य रक्षां रामनामभिः रामेति नामपुत्रेति रामचन्द्रेति वस्मरन् नरो न लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताग्नि सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामसकलपदाम् अभिरामस्त्रिलोकानां रामश्रीवंशन प्रभो तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीका विशालाक्षौ चीदकृष्णार्चनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायतां नरकोत्तमौ आतसज्जधनुषा ईशस्पृशा अक्षया शुगनिशङ्गसंज्ञनौ रक्षणाय मम राम लक्ष्मण आकृतपति सदैव गच्छतां सन्नद्धकवची कट्की चापबाणधरो युवा वच्छन्मनोरथोऽस्माकं राम पातु स लक्ष्मणः रामो दशरथी शूरो लक्ष्मणानुचरो बली काकोत्सपुरुषः पूर्णः कौसल्ययो रघोत्तमः।